उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् वृत्तोत्पुल्लविशालाक्षं विपक्षक्षयदीक्षितं वृत्तोत्पुल्लविशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्तविश्वाण्डं विष्णुमुग्रं नमाम्यहं निनादत्रस्तविश्वाण्डं विष्णुमुग्रं नमाम्यहम् सर्वैरवध्यतां प्राप्तं सबलौघं तिते सुतं सर्वैरवध्यतां प्राप्तं सबलौघं दिते सुतं नखाग्रैषकलीचक्रे यस्तं वीरं नमाम्यहं नखाग्रैषकलीचक्रे यस्तं वीरं नमाम्यहम् पादावष्टब्दपातालं मूर्धाविष्टत्रिविष्टपं पादावष्टब्दपातालं मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहं ज्योतिंष्यर्केन्दुनक्षत्र ज्वलनादीन्यनुक्रमात् ज्योतिंष्यर्केन्दुनक्षत्र ज्वलनादीन्यनुक्रमात् ज्वलन्ती तेजसा यस्य तं ज्वलन्तं नमाम्यहं ज्वलन्ती तेजसा यस्य तं ज्वलन्तं नमाम्यहं सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा जानाति यो न मां याध्यं तमहं सर्वतोमुखं जानाति यो न मां याध्यं तमहं सर्वतोमुखम् नरवत्सिंहवच्चैव रूपं यस्य महात्मनः नरवत्सिंहवच्चैव रूपं यस्य महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहं महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहं यन्नामस्मरणात् भीताः भूतवेतालराक्षसाः यन्नामस्मरणात् भीताः भूतवेतालराक्षसाः रोगात्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहं रोगात्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम् सर्वेऽपि यं समाश्रित्य सकलं भद्रमश्नुते सर्वेऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहं श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यहं भक्तानां नाशयेद्यस्तु
मृत्युमृत्युं नमाम्यहं नमस्कारात्मकं यस्मै विधायात्मनिवेदनं नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्नुते तं नमाम्यहं त्यक्तदुःखोऽखिलान् कामान् अश्नुते तं नमाम्यहं दासभूताः स्वतः सर्वे ह्यात्मानः परमात्मनः दासभूताः स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहम् अतोऽहमपि ते दासः इति मत्वा नमाम्यहम् शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत् तस्य श्रीविद्यायुश्री च वर्धते त्रिसन्ध्यं यः पठेत् तस्य श्रीविद्यायुश्री च वर्धते।